శ్రీ గురుగీత తృతీయోధ్యాయ అద తృతీయోధ్యాయ జగరిష్యే నమ అథ కామ్య జపస్థానం కథయామి వరాననే సాగరాంతే సరిత్తీరే తీర్థే హరిహరాలయే శక్తి దేవాలయే గోష్ఠే సర్వదేవాలయే శుభే వటస్య धात्रे मूले वटस्य धात्रे मूले वामटे वृंदावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत्समारभे व्याप्येन जपया जयमाप्नोति जपसिद्धिं फलं तथा हीनं कर्म त्यजेत् सर्वं गृहीतस्थानमेव च मशाने बिल्वमूले वा वटमूलान्तिके तथा युज्यन्ति कानके मूले सूतवृक्षस्य सन्निधौ पीतासनं मोहने तु ह्यसितं चाभिकाचारिके ज्ञेयं शुक्लं च शात्यं सञ्चद्धं वश्ये रक्तं प्रकीर्तितं जपं हीनासनं कुर्वन् हीनकर्मफलप्रदं गुरुगीतां प्रयाणे वा संग्रामे रिपुसङ्कटे जपं जयमवाप्नोति मरणे मुक्तिदायिका सर्वकर्माणि हिज्यन्ति गुरुपुत्रेण संचयः गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यदा निष्ठया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वज्ञं गुरुते सदा स एव सद्गुरुः साक्षात् सदसद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रपीठे चरन्ति च आसनस्थासेना वा गच्छन्तस्तिष्ठतोऽपि वा अश्वारूढा गजारूढाः सुषुप्ता जागृतोऽपि वा शुचिर्भूता ज्ञानवन्तो गुरुगीतां जपन्ति ये तेषां दर्शनसंस्पर्शात् दिव्यज्ञानं प्रजायते अमुद्रे वै यथा तोयं क्षीरे क्षीरं जले जलं भिन्ने कुम्भे यदाकाशं तदात्मा परमात्मनि तदैव ज्ञानवान् जीवः परमात्मनि सर्वदा ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशं यत्र कुत्र दिवानिशम् एवं विधो महायुक्तः सर्वत्र वर्तते सदा तस्मात् सर्वप्रकारेण गुरुभक्तिं समाचरेत् गुरुसन्तोषाणादेव मुक्तो भवति पार्वती मणिमादिषु भोक्तृत्वं कृपया देवि जायते साम्येन रमते ज्ञानी दिवा वा यदि वा निशि एवं विदो महामौनी त्रैलोक्यसमतां व्रजेत् अथ संसारिणः सर्वे गुरुगीता जपेन तु सर्वान् कामांस्तु भुञ्जन्ति त्रिसत्यं मम भाषितं सत्यं सत्यं पुनः सत्यं धर्मसारं मयोदितं गुरुगीता समं स्तोत्रं नास्ति तत्त्वं गुरोः परं गुरोर्देवो गुरुर्धर्मो गुरौ निष्ठौ परं तपः गुरो परतरं नास्ति त्रिवारं कथयामि ते धन्या माता पिता धन्यो गोत्रं धन्यं कुलोद्भवः धन्या च वसुधा देवी यत्र स्यात् गुरुभक्तता आकल्पजन्मकोटीनां यज्ञव्रततपक्रिया ताः सर्वा सबला देवी गुरुसन्तोषमात्रतः शरीरमिन्द्रियं प्राणमर्धं स्वजनबन्धुता मातृकुलं पितृकुलं गुरुरेव न संशयः मन्दभाग्या यशक्ताश्च ये जनानानुमन्वते गुरुसेवासु मुमुखाः पच्यन्ते नरकेषु अशुचौ विद्याधनं बलं चैव तेषां भाग्यं निरर्धकं येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती ब्रह्मा विष्णुश्च रुद्रश्च देवाश्च पितृकिन्नराः सिद्धचारणयुक्ताश्च अन्ये च मुनयो जनाः गुरुभावः परं तीर्थ अन्यतीर्थं निरर्धकं सर्वतीर्थमयं देवी
श्रीगुरो चरणाम्बुजं कन्याभोगरता मन्दाः स्वकान्ताय परमुखा अतः परं मया देवी कथितं नाम प्रिये इदं रहस्यमास्पष्टं वक्तव्यं च वरानने सुगोप्यं च तवाग्रेतो ममात्मप्रीतये सति स्वामिमुख्य गणेशाद्यान् वैष्णवादीं च पार्वती न वक्तव्यं महामाये पादस्पर्शं कुरुष्व मे अभक्ते वञ्चके दूते पाषण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरवो बहवः सन्ति शिष्यवित्तापहारकाः तमेकं दुर्लभं मन्ये शिष्यवृत्तापहारकं चातुर्यवान् विवेकी च अध्यात्मज्ञानवान् शुचिः मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरवो निर्मला शान्ता साधवो मितभाषिणः कामक्रोधविनिर्मुक्ता सदाचारा जितेन्द्रिया सूचकादिप्रभेदेन गुरवो बहुधा स्मृताः वयं सम्यक् परीक्ष्याद तत्त्वनिष्ठं भजेच्छुदि वर्णजालमिदं तद्वद्बाह्यशास्त्रं तु लौकिकम् अस्मिन् देवि समध्यस्थं सगुरुसूचकस्मृतः वर्णाश्रमोचितां विद्यां धर्माधर्मविधायिनीं प्रवक्तारं गुरुं विद्धि वाचकं तिथि भारती परिति पार्वती पञ्चाक्षरादिमन्त्राणाम् उपदेष्टातु पार्वती सगुरुर्बोधको भूयादुभयोरयमुत्तमः मोहमारणवश्यादि तुच्छमन्त्रोपदेशिनं निषिद्धगुरुरित्याहुः पण्डिता तत्त्वदर्शिनः अनित्यमिति निर्दिश्य संसारं सङ्कटालयं वैराग्यपथति अदर्शीयः सगुरुर्विहितप्रिये तत्त्वमस्यादिवाक्यानाम् उपदेष्टातु पार्वती कारणाख्यो गुरुप्रोक्तो भवरोगनिवारकः सर्वसन्देहसन्दोहनिर्मूलनविचक्षणः जन्ममृत्युभयज्ञो यः स गुरुः परमो मतः बहुजन्मकृतात् पुण्यं लभते असौ महागुरुः लब्ध्वामुं न पुनर्याति शिष्यः संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वप्रयत्नेन सेव्यो हि परमो गुरुः निषिद्धगुरुशिष्यस्थो दुष्टसङ्कल्पदूषितः ब्रह्मप्रलयपर्यन्तं न पुनर्याति मत्यताम् एवं श्रुत्वा महादेवी महादेववचस्तदा अत्यन्तविह्वलमनः शङ्करं परिपृच्छति पार्वत्युवाच नमस्ते देववा देवदेवात्र श्रोतव्यां किञ्चिदस्ति मे श्रुत्वा त्वद्वाक्यमधुना भृशं स्वाद्विफलं मनः श्रुत्वा तद्वाक्यमधुना भृशं स्याद्विफलं मनः स्वयं मूढा मृत्युभीता सुकृता विरतिं गताः दैवान्निषिद्धगुरुगा यदि तेषां तु का गतिः श्रीमहादेव उवाच शृणु तत्त्वमिदं देवी यदा स्याद्विरतो नरः तदा सावधिकारीति प्रोच्यते श्रुतिमस्तकैः अखण्डैकरसं ब्रह्माणि च मुक्तं निरामयं स्वस्मिन् सन्दर्शितं येन स भवेदस्यं देशिकः जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजायं परमो गुरुः मोहादिरहितः शान्तो नित्यतृप्तो निराश्रयः तृणीकृत ब्रह्मविष्णुवैभवः परमो गुरुः सर्वकालविदेशेषु स्वतन्त्रो निश्चलः सुखी अखण्डैकरसास्वादतृप्तो हि परमो गुरुः द्वैताद्वैतविनिर्मुक्तः स्वानुभूतिप्रकाशवान् अज्ञानान्धतमश्चेत्ता सर्वज्ञः परमो गुरुः यस्य दर्शनमात्रेण मनसः स्यात् प्रसन्नता स्वयं भूया धृतिः शान्तिः स भवेत् परमो गुरुः
सिद्धिजालं समालोक्य योगिनां मन्त्रवादिनां तुच्छाकारमनोवृत्तिः यस्यासौ परमो गुरुः स्वशरीरं शवं पश्यन् तथा स्वात्मानमद्वयं यस्त्रीकनकमोहग्नः स भवेत् परमो गुरुः मौनी वाग्मीति तत्त्वज्ञो द्विधाभूत् शृणु पार्वती न कश्चिन्मौनिनां लोभो लोकेऽस्मिन् भवति प्रिये वाग्मी तु तत्त्वाग्मीतुत्कटसंसार सागरोत्तारणक्षमः यतोऽसौ संशयच्छेत्था शास्त्रयुक्त्यनुभूतिभिः गुरुनाम जपाद्देवी बहुजन्मार्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमन्वपि श्रीगुरो सदृशं दैवं श्रीगुरो सदृशः पिता गुरुध्यानसमं कर्म नास्ति महीतले कुलं धनं बलं शास्त्रं बान्धवा सोदरा इमे मरणेनोपयुज्यन्ते गुरुरेको हि तारकः कुलमेव पवित्रं स्यात् सत्यं स्वगुरुसेवया तृप्ताश्चु सकला देवा ब्रह्माद्या गुरुतर्पणात् गुरुरेको हि जानाति स्वरूपं देवमव्ययं तज्ज्ञानं यत्प्रसादेन नान्यदा सहस्रकोटिभिः स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपो जपादिकं देवी सकलं बालजल्पवत् शिवं केचिद्धरिं केचिद्विजिं केचित्तु केचन शक्तिं दैवमिति ज्ञात्वा विवदन्ति वृथा नराः न जानन्ति परं तत्त्वं गुरुदीक्षा पराङ्मुखाः भ्रान्ताः पशुसमाह्येते स्वपरिज्ञानवर्जिताः तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रिये गुरुं विना न जानन्ति मूढास्तत्परमं पदं विद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ते सर्वकर्माणि गुरो करुणया शिवे कृताया गुरुभक्तेषु वेदशास्त्रानुसारतः मुच्यते पातकात् घोरात् गुरुभक्तो विशेषतः दुस्सङ्गं च परित्यज्य पापकर्म परित्यजेत् चित्तचिह्नमिदं यस्य तस्य दीक्षा विधीयते चित्तत्यागनियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते एतल्लक्षणयुक्तत्वं सर्वभूतहिते रतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते क्रियया चान्वितं पूर्वं दीक्षाजालं निरूपितं मन्त्रदीक्षाविदं साङ्गोपाङ्गं सर्वं शिवोदितं क्रियया क्रियया स्याद्विरहितां गुरुसायुज्यदायिनीं गुरुदीक्षां विना को वा गुरुत्वाचारपालकः सिक्तो न चापि सिक्तो वा दैशिकाङ्गसमाश्रयेत् तस्य जन्मास्ति सफलं भोगमोक्षफलप्रदम् अत्यन्तचित्तपक्वस्य श्रद्धाभक्ति तस्य च प्रवक्तव्यमिदं देवी ममात्मप्रीतये सदा रहस्यं सर्वशास्त्रेषु गीताशास्त्रमिदं शिवे सम्यक् परीक्ष्य व्यवक्तव्यं साधकस्य महात्मनः सत्कर्म परिपाकश्च चित्तशुद्धिश्च धीमतः साधकस्यैव वक्तव्या गुरुगीता प्रयत्नतः नास्तिकाय कृतज्ञाय दाम्भिकाय शटाय च भक्ताय विभक्ताय न वाच्येयं कदाचन श्रीलोलुपाय मूर्खाय कामोपहतचेतसे निन्दकाय न वक्तव्या गुरुगीता स्वभावतः सर्वपापप्रशमनं सर्वोपद्रववारकं जन्ममृत्युहरं देवी गीताशास्त्रमिदं शिवे हृदिसारमिदं देवी सर्वमुक्तसमासतः नान्यदा सद्गति पुंसां विना गुरुपदं शिवे बहुजन्म कृतात् पापादय मद्दो न रोचते जन्मबन्धनिवृत्त्यर्थं गुरुमेव भजेत् सदा अहमेव जगत्सर्वमहमेव परं पदम् एतज्ज्ञानयतो भूयात् तं गुरुप्रणमाम्यहम्। अलं विकल्पैरहमेव केवलं मयि स्थितं विश्वमिदं चराचरं
इदं रहस्यं मम येन दर्शितं सवन्दनीयो गुरुरेव केवलम् यस्यान्तं नादिमद्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो न पुंसो न च स्त्री नाकारं नो विकारं न हि जनि मरणं चास्ति पुण्यं न पापं नो तत्त्वमेकं सहज समरसं सद्गुरुं तं नमामि नित्याय सत्याय चिदात्मकाय नव्याय भव्याय परात्पराय शुद्धाय बुद्धाय निरञ्जनाय नमोस्तु नित्यं गुरुशेखराय सच्चिदानन्दरूपाय व्यापिने परमात्मने नमः श्रीगुरुनाथाय प्रकाशानन्दमूर्तये सच्चानन्दस्वरूपाय बोधैकसुखकारिणे नमो वेदवेद्याय वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे नमस्ते नाथ भगवन् शिवाय गुरुरूपिणे विद्यावतार संसिद्ध्यै स्वीकृतानेकविग्रहः नवाय नवरूपाय परमार्थैकरूपिणे सर्वज्ञानसमो भेदभानवे चिद्घनायते स्वतन्त्राय दयाक्लुप्ता विग्रहाय शिवात्मने परतन्त्राय भक्तानां भव्यानां भव्यरूपिणे विवेकिनां विवेकाय विमर्शाय विमर्शिनां प्रकाशिनां प्रकाशाय ज्ञानिनां ज्ञानरूपिणे पुरस्तात् पार्श्वयो पृष्ठे नमस्कुर्यादुपर्यदः सदा मच्चित्तरूपेण विदेहि भवदासनं श्रीगुरुं परमानन्दं वन्दे ह्यानन्दविग्रहं यस्य सन्निधिमात्रेण चिदानन्दायते मनः नमोऽस्तु गुरवे तुभ्यं सहजानन्दरूपिणे यस्य वागमृतं हन्ति विषं संसारसंज्ञकं नानायुक्तोपदेशेन तारिता शिष्यसन्ततिः तत्कृपासारवेदेन गुरुचित्पदमच्युतम् अच्युताय नमस्तुभ्यं गुरवे परमात्मने स्वारामोक्तपदेच्छूनां दत्तं येनाच्युतं पदम् अच्युताय नमस्तुभ्यं गुरवे परमात्मने सर्वतन्त्र स्वतन्त्राय चिद्घनानन्दमूर्तये नमोऽस्त्वच्युत नमो अच्युताय गुरवे अज्ञानध्वान्तैकभानवे सिद्धसन्मार्गपटवे कृपापीयूषसिन्धवे ओमच्युताय गुरवे शिष्यसंसारसेतवे बद्धकार्यैकसिंहाय नमस्ते चित्सुकात्मने गुरुनामसमं दैवं न पिता न च बान्धवा गुरुनामसमस्वामी नेतृजं परमं पदम् एकाक्षरप्रदातारं यो गुरुं नैव मन्यते श्वानयो निजितं गत्वा चाण्डालेष्वपि जायते गुरुत्यागात् भवेत् मृत्युः मंत्रत्यागात् दरिद्रतः गुरुमन्त्रपरित्यागी रौरवं नरकं व्रजेत् शिवक्रोधात् गुरुस्तात्स्राता गुरुक्रोधात् शिवो नहि तस्मात् सर्वप्रयत्नेन गुरोराज्ञां न लङ्घयेत् संसारसागरसमुद्धरणैकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवरोगविनाशमन्त्रं वन्दे महाभयकरं गुरुराजमन्त्रं सप्तकोटिमहामन्त्राश्चित्तविभ्रमकारका एक एव महामन्त्रो गुरुरित्यक्षरद्वयम् एवमुक्त्वा महादेवः पार्वतीं पुनरब्रवीत्
ఇదమేవ పరం తత్వం శృణు దేవి సుఖావహం గురుతత్వమిదం దేవి సర్వముక్తం సమాసతః రహస్యమిదమవ్యక్తం నవదేద్యస్య కశ్చిత్ నమృషా స్యాదియం దేవి మదుక్తి సత్యరూపిణి గురుగీతా సమం స్తోత్రం నాస్తి నాస్తి మహీతలే గురుగీతామిమాం దేవి భవదుఃఖ వినాశినీం గురుదీక్షా విహీనస్య పురతో న పఠేత్ క్వచిత్ రహస్యమత్యంత రహస్యమేతన్న పాపిన లభ్యమిదం మహేశ్వరి అనేక జన్మార్జిత పుణ్యపాకాద్గురోస్తు తత్వం లభతే మనుష్యః యస్య ప్రాసాదాదహమేవ సర్వం మయ్యేవ సర్వం పరికల్పితం చ ఇత్తం విజానామి తదాత్మరూపం తస్యాంగ్రిపద్మం ప్రణతోస్మి నిత్యం అజ్ఞానతిమిరాంధస్య విషయాక్రాంతచేతసః జ్ఞానప్రభాప్రదానేన ప్రసాదం కురు మే ప్రభో इति श्रीस्कन्दपुराणे उत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीता समाप्तः मङ्गलम् मङ्गलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मङ्गलं मङ्गलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मङ्गलं मङ्गलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मङ्गलम् शुभं भूयात् लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।